अथ नवग्रहस्तोत्रम् भास्वान्मे भासयेत्तत्त्वं चन्द्रश्चाह्लादकृद् भवेत् मङ्गलो मङ्गलं दद्यात् बुधश्च बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे रहयेद्रोगं ग्रहाः सन्तु करग्रहाः नवन्नवं ममैश्वर्यं दिशन्त्वेते नवग्रहाः शनेरिनमणे सूनो ह्यनेकगुणसन्मणे अरिष्टं हर मे भीष्टं कुरु मा कुरु सङ्कटं हरेरनुग्रहार्थाय शत्रूणां निग्रहाय च वादिराजयति प्रोक्तं ग्रहस्तोत्रं सदा पठेत् इति श्रीभाव्यसमीरवादिराजतीर्थ श्रीचरणविरचितं नवग्रहस्तोत्रम्।